व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिप्लावयन्माम् आविर्भूयादनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य षष्ठाध्यायस्य चतुर्थपादस्य विचारः चलति। अद्य एरनेकाचो संयोगपूर्वस्य उष्णवोः सार्वधातुके ऊदुधाय गोहः एतेषां सूत्राणां विचार अपि च वर्षाभ्यश्च इत्येतेषां सूत्राणामत्र विचारः जायमानो वर्तते। तत्र तावत् एरनेकाचो संयोगपूर्वस्य इति सूत्रविषये पूर्वं काशिकादृष्ट्या अनन्तरं महाभाष्यदृष्ट्या विचारः क्रियते। अत्र तावत् एरनेकाचो संयोगपूर्वस्य इत्यस्मिन् सूत्रे अत्र धातोः इत्यस्य अनुवृत्तिर्भवति। धातोः इति पदं तावत् वर्तते। इतः पूर्वम् एकं सूत्रमस्ति। तत्र कथयामि तावत् सूत्रं विलोक्य अत्र धातोः इत्यस्य अनुवृत्तिरत्र भवति। तत्र अत्वसन्तश्च अधातुः इति अधातुः इत्यस्मात् धातोः इत्यस्य अनुवृत्तिर्जायते। इतः पूर्वमपि एकं सूत्रं वर्तते यत् अत्र अतः अनेन सूत्रेण अत्र विचारः क्रियते। धातुः इति संयोगः तेन संयोगः विशेषः अर्थात धातुना संयोगः विशेष्यते इत्यर्थः। तो एवं रूपेण तत्र विग्रहं विधाय एतस्य अर्थः सम्पद्यते। धातोः अवयवः संयोगपूर्वः यस्मात् इवर्णात् न भवति असौ असंयोगपूर्वः तदन्तस्य अंगस्य अनेकाचः अचि परतः यणादेशः भवति इति एतस्य सूत्रस्य तात्पर्यं जायते। अत्र तावत् प्रयोगः एतस्य वर्तते निन्यतुः निन्युः इति प्रयोगः अत्र आगतः वर्तते। अत्र एतद्विषये तत्र निन्यतुः यत्र निनाय निन्यतुः निन्युः अत्र नी प्रापणे धातुः लिट्लकारः
तत्र प्रथम पुरुष द्विवचने तस् प्रत्यय तस्य स्थाने अतुस् इति आदेशः एवं बहुवचने तत्र झि प्रत्यय तस्मात् उस् इति आदेशः फलतः अत्र नि अतुस् नि उस् इति भवति द्वित्वादिकारे कृते सति अत्र निनि अतुस् नि तत्र निनि उस् इति भवति अत्र यङादेशस्य प्राप्तिर्वर्तते अचष्ण धातु भवामिर् इति सूत्रेण तत्सूत्रं प्रवाद्य अनेन यण् विधीयते अत्र धातोः अवयवः संयोगः पूर्वः यस्मात् वर्णात् न अत्र धातु भवति नि इति तदवयवत्वेन संयोगः कश्चन नास्ति इति कृत्वा असंयोगपूर्वः अत्र नि धातु भवति तदन्तस्य अंगस्य तदन्तम अंगम भवति अत्र निनि इति निनि उभयत्र तर्हि तस्य अनेकाचः अनेकाचो भवति द्वित्वाधिकारी अभ्यासाधिकारी सति अतः अत्र यण् कार्यं भवति तेन निन्यतुः निन्युः भवति एवं उन्यौ उन्यः ग्रामण्यो ग्रामण्यः तत्र उन्नयतीति उन्नीहि एवं अत्र किप् प्रत्ययः तत्र उन्यौ उन्यः इति जायते अत्रापि उत् इति उपसर्गसत्वात् तस्य अंगस्य अनेकास्त्वम् आयाति इति कृत्वा अत्रापि यण् कार्यं भवति अत्र यद्यपि संयोगः भवति तकारणकारयोः किन्तु धातुवयोः संयोगः सः नास्ति इति कृत्वा अत्रापि यण् कार्यं जायते एवमेव ग्रामण्यो इत्यत्र ग्रामं नयति इति ग्रामणीः ग्रामण्यौ ग्रामण्यः अत्रापि तत्र यण् कार्यं जायते एरिति किम् अत्र उक्तं भवति धातोः अवयवः संयोगपूर्वः यस्मात् वर्णात् न भवति एवं यस्मात् इवर्णात् न भवति धातोवयवः संयोगपूर्वः यस्मात् इवर्णात् नास्ति अत्र इवर्णः यः वर्तते तस्मात् पूर्वं धात्वयवः संयोगः न भवेत् इति एव कथनं वर्तते तेन किम् आयाति यत्र कुत्रापि तत्र इवर्णः इति विषये उक्तम् अस्ति उवर्णः चेद् वर्तते रिवर्णः चेद् वर्तते तत्र एतस्य प्राप्तिर्नास्ति उवर्णः इति विषये ईवर्ण विषये एव एतस्य सूत्रस्य प्रवृत्तिः भवति तेन असंयोगपूर्वग्रहणम् ईवर्ण विशेषणं यथा स्यात् अंग विशेषणं मा भूत् इति कृत्वा अत्र इह इति कथनं वर्तते तेन लुलु अतुस् लुलु उस् इत्यत्रापि चेत् ईवर्णः इति कथनं न स्यात् तर्हि अत्रापि किं स्यात् यण् स्यात् किन्तु ईवर्णः उच्यते ईवर्णात् न स्यात् तर्हि किं भवेत् अत्र अचः इति स्यात् यतोहि यत्र कुत्रापि तत्र एवं कार्यं भवति तत्र अचः अनुवृत्तिर्जायत एव इति कृत्वा अत्रापि अच् इति स्यात् किन्तु ईवर्णस्य सत्त्वात् समेषां तत्र अप्रवृत्तिर्भवति इति कृत्वा अत्र लुलु अतुस् लुलु उस् इत्यत्रापि यण् प्राप्तिर्न भवति वर्णाभावात् इति कृत्वा लुलुवतुः लुलुवुः इत्यत्र उमङ् एव आदेशः भवति इत्येतत् ओसुप् इति नियमादपि सिद्ध्यति अर्थात् ओसुप् यदि अपरं सूत्रं तस्मात् सूत्रात् पश्चात् वर्तते तेनापि तत् कार्यं नियमात् भवति इति उक्तं वर्तते अनेकाचः इति किं तत्र नियौ नियः केवलं नि यदा भवति तदा अनेकाच्त्वाभावात् अत्र यण् कार्यं न भवति फलतः अत्र यङ् आगमे सति अत्र यङ् आदेशे सति नियौ नियः इति जायते असंयोगपूर्वस्य इति किं यवक्रियौ तो यवं क्रीणाति इति यवक्रीहि अत्र क्री धातुः अत्र रकार ककारयोः संयोगः भवति इकारात् प्राक् स च संयोगः धात्वयव सम्बद्धः वर्तते इति कृत्वा अत्र तत्र यण् कार्यं न भवति यवक्रियौ यवक्रियः इत्यत्र धातुना संयोग विशेषणं किं धात्वय संयोग पूर्वो न भवति य ईवर्णः इति यत् उक्तं वर्तते तत् कथम् इहापि न स्युः न स्यात् उन्यौ उन्यः इत्यत्रापि यतोहि अत्र धातुः संयोग केवलं संयोगपूर्वः न भव संयोग तत्र एवं स्यात् चेत् तत्र संयोगः पूर्वः यस्मात् वर्णात् न भवति यस्मात् वर्णात् न भवति केवलं इत्थं कथ्यते
धात्वयव इत्यनोच्यते तर्हि उन्नीयौ उन्नीयः इति स्यात् उन्यौ उन्यः इति न स्यात् यतो यत्रापि संयोगः वर्तते किन्तु सः संयोगः अत्र तथा नास्ति अर्थात् धात्वयव संयोगः नास्ति इति कृत्वा अत्र गतिकारकाभ्याम अन्य पूर्वस्य नेष्यते अर्थात यत्र धातोः पूर्वं गति संज्ञकं पदं वर्तते अथवा कारकं वर्तते तदा तत्र यण कार्यं भवति किन्तु गतिकारकाभ्याम इतरस्य पूर्वपदस्य सत्वात् तत्र यण कार्यं न भवति यथा परमनीयौ इत्यत्र परमश्चासौ नीहि इति परमनीहि अत्र परम शब्दः न तु गतिसंज्ञकः न च कारकसंज्ञकः इति कृत्वा तस्मात् पूर्वात् नी धातुः अत्र अनेकाच्त्वेपि अत्र यण कार्यं न भवति तेन इयङ् आदेशे सति परमनीयौ परमनीयः इति जायते। तो एवं एतस्य सूत्रस्य विषये अत्र विचारः सञ्जातः। अग्रे तावत् भाष्यदृष्ट्या वयं विचारयामः भाष्यकारः एतस्मिन् विषये कथं स्वीयं विवेचनं विदधाति तत्र तावत् गतिकारक क्षमतां तत्र तावत् भाष्यकारः पूर्वम् एवमेव तत्र कथयति इह कस्मान् न भवति ब्राह्मणस्य नियौ ब्राह्मणस्य नियः तदा उच्यते ब्राह्मणस्य नियौ ब्राह्मणस्य नियः इति न भवति कथम् उच्यते अङ्गाधिकारात् अत्र अङ्गाधिकारस्य सत्त्वात् अङ्गस्य इति वर्तते तत्र ब्राह्मणस्य नियौ इत्यत्र नी शब्दः अनेकाच् न भवति यतो हि अङ्गः यः अङ्ग यद् वर्तते तद् एकाच् वर्तते न तु अनेकाच् वर्तते अतः तस्मात् अत्र यद्यपि संयोगपूर्वः नास्ति धातोः संयोगपूर्वः किन्तु अनेकाच्त्वं नास्ति इति कृत्वा अत्र न प्रवृत्तिर्भवति एवं रूपेण अत्र उक्तं वर्तते। अत्र ब्राह्मणस्य नियौ इत्यत्र अन्येभ्योऽपि दृश्यते इति ताच्छिल्यादिषु नियः अत्र क्युप् प्रत्ययः ततः कर्मणा सम्बन्धः वर्तते कर्मणा सम्बन्धः सत्त्वात् ब्राह्मणे इति कर्म वर्तते अर्थः कारकं भवति किन्तु कर्तृकणोः कृत् इति सूत्रेण अत्र षष्ठी भवति तेन अत्र कारकपूर्वकस्य सत्त्वात् नि इत्यस्य अत्र यणः भवेत् इति एवं विचारे अयं प्रश्नः वर्तते। तो सत्यविवाह पूर्वं कर्मणा सम्बन्धे परत्वात् सोपदं सत्सु दिशिति क्युपं बाधित तच्छीलकः अत्र क्युप् प्रत्ययः एवं रूपेण एतस्य विग्रहः वर्तते। तो अंगाधिकारात् तद् अंगस्य इति वर्तते एवं परम नियौ परम इत्यत्रापि प्राप्नोति किन्तु गतिकारक पूर्वस्य एव इष्यते इति नियमस्य सत्त्वात् अत्र परम नियौ परम नियः तत्र न भवति। ब्राह्मणस्य नियौ इत्यत्र कारक पूर्वत्वं यद्यपि वर्तते किन्तु कारक पूर्वकस्य नि इत्यस्य तत्र अंगत्वं नास्ति इति कृत्वा तत्र प्रवृत्तिर्नैव जायते इति कथनस्य आशयः। अग्रे तावत् वार्तिककारः कथयति यणादेशः स्वरपदपूर्वोपधस्य च यणादेशः स्वरपूर्वोपधस्य पदपूर्वोधस्य इति वाच्यम् अर्थात स्वरपूर्वोपधस्य पदपूर्वोपधस्य च वाच्यम् स्वरपूर्वा च यस्य उपधा पदपूर्वा च यस्य उपधा तस्य वाच्यम्। स्वरपूर्वा इति उपधा वर्तते अत्र निन्युः इत्यत्र निनि अतुस् इत्यत्र अत्र स्वरपूर्वा उपधा वर्तते स्वरः पूर्वः यस्याः उपधायाः तथा भूता उपधा स्वरपूर्वा उपधा भवति एवं पदपूर्वा उपधा वर्तते। तो निन्यतु हि इत्यत्र तु स्वरपूर्वा उपधा वर्तते निनि अत्र उपधायां नकारः भवति तस्मात् पूर्व निघटकः इकारः वर्तते अतः स्वरपूर्वा उपधा अत्र वर्तते निनि अतुस् निनि उस् इत्यत्र पदपूर्वा उपधा वर्तते उत नि इत्यत्र यतोहि अत्र उत तत्र नि इति उपधा भूतः नकारः तस्मात् अत्र उत इति पदं वर्तते इति कृत्वा अत्र भवति।
एवं अत्र उन्यौ उन्यः एवं उद्ध्यौ उद्ध्यः इति भवति। उद्दधाति इति उद्धीः, अत्रापि तथैव ध्यै चिन्तायाम् उद्ध्यायति इति उद्धीः। अत्र क्विप् प्रत्यय कृते अत्र संप्रसारणादिकार्ये कृते उद्धीः इति भवति। एवं उभयपूर्व ग्रामणिः, अत्र ग्राम इति कारकत्वं वर्तते, पदत्वम् अस्ति। नि इत्यस्मात् पूर्वम् अकारः म घटकः अकारः वर्तते इति उभयपूर्व अयं तत्र प्रयोगः भवति। ग्रामण्यो ग्रामण्यः, सेनान्यौ सेनान्यः इति। अतः अत्र एतस्य विषये अत्र चिन्तनम् अस्ति। उच्यते असंयोग पूर्वे ह्यनिष्ट प्रसंगः। असंयोग पूर्वस्य इत्युच्यमाने अनिष्टं प्रसज्येत। उन्यौ उन्यः उद्ध्यौ उद्ध्यः। अत्र कथम् असंयोग पूर्वस्य इति प्रतिषेधः प्रसज्येत। असंयोग पूर्व इति अनिष्ट, अत्र तु संयोगः पूर्वः वर्तते। उन्यौ इत्यत्रापि तत्र तकार नकारयोः संयोगः वर्तते, उद्ध्यौ दकार धकारयोः संयोगः वर्तते इति कृत्वा असंयोगपूर्वत्वम् अत्र नास्ति, संयोगपूर्वत्वं वर्तते। अतः अत्र यण् कार्यस्य प्रतिषेधः स्यात् इति कथितं वर्तते। तर्हि असंयोगपूर्वः हि अनिष्टप्रसंगः इत्युक्तं वर्तते। एतद्विषये अत्र विचारः भवति। तत्र उच्यते तत्तर्हि वक्तव्यम्, अर्थात् एवं यणादेशः स्वरपदपूर्वोपधस्य च इति वक्तव्यं वा न वा वक्तव्यम्, अथवा असंयोगपूर्वे अनिष्टप्रसंगः इति तद् वक्तव्यं वा न वा वक्तव्यम्, किं करणीयम् एतस्मिन् विषये। उच्यते तत्तर्हि वक्तव्यं न वक्तव्यम्। धातोः इति वर्तते, धातुना संयोगं विशेषयिष्यामः। अर्थात संयोग पूर्व इति अनिष्ट प्रसंग एतस्य वारणाय कश्चन नियमः करणीयः। उच्यते कस्यचित् नियमस्य आवश्यकता नास्ति, धातुः इत्यस्य अनुवृत्तिर्वर्तते। धातु इत्यनुवृत्तेः सत्त्वात् धातुना संयोगं विशेषयिष्यामः। तो धातुना अत्र संयोगस्य विशेषणं भवति। अर्थात कथं भूतः संयोगः स्यात्, यः धातोः संयोगः। धातुः संयोग इत्युक्ते धात्वयव संयोगः। तो धातुर्यः संयोग तत्पूर्वस्य न, उपसर्जनम वै संयोगः न चोपसर्जनस्य विशेषणमस्ति। अत्र संयोगः कथं भूतः, विशेषणभूतः। उपसर्जनं नाम विशेषणं, तो उपसर्जनस्य उपसर्जनं न भवति, अर्थात् विशेषणस्य विशेषणं न भवति। सर्वाणि अपि विशेषणानि विशेषस्यैव विशेषबोधकानि भवन्ति, न तु विशेषणस्य कस्यचित्। तो संयोगपूर्वस्य इत्यत्र प्रतीयमानस्य अन्यपदार्थस्य सृजनं संयोगः अत्र भवति, न विशेषणस्य विशेषणान्तरयोगः इति नियमः अत्र भवति। कथं विशेषणयोगः अत्र स्यात् इति प्रश्नः जागर्ति। तद्विषये अत्र भाष्यकारः कथयति। धातोः इत्यनुवर्तमानसामर्थ्यात् उपसर्जनस्यापि विशेषणं भविष्यति। यद्यपि एतत् सत्यं, विशेषणस्य विशेषणं न भवति, उपसर्जनम् अर्थात् विशेषणमेव अप्रधानम् इत्यर्थः। तो धातोः इत्यस्य अनुवर्तन सामर्थ्यात् उपसर्जनस्य विशेषणं भविष्यति इति भाष्यकारस्य कथनं वर्तते। अपि च अस्ति अन्यत् धातोः इत्यनुवृत्तौ प्रयोजनं। धातोः इति अनुवृत्तौ प्रयोजनमपि अन्यत् वर्तते। किं वर्तते, इवर्णं विशेष्यते, इवर्णस्य विशेषणं भवति। उच्यते नहि तदस्ति प्रयोजनं, एतत् प्रयोजनं नास्ति। यद्यधातोः इति इवर्णं भवितव्यं तस्य यणादेशेन इको यणच् इति। तात्पर्यं किं वर्तते, तत्र धातु संबंधी यण, धातु भिन्न संबंधी यण। तो धातु संबंधी यण यद् भवति तत् अनेन सूत्रेण क्रियते। अधातु संबंधी तत्र यत् यण भवति तत्र इको यण इति सूत्रेण क्रियते। तो यद्धि अधातोः इवर्णं भवितव्यं तस्य यणादेशेन यणु इको यणच् इत्यनेन भवितव्यम्। अतः अत्र तस्य प्रयोजनम् अत्र न भवति। अस्ति अन्यत् तत्र धातु इत्यनुवृत्तौ प्रयोजनं यद् भवता उक्तं तन्नास्ति। अविद्यमान धात्वव्यय संयोग पूर्वस्य यण इष्यते इत्येवं धातोः ग्रहणम् अत्र वर्तते। अन्य पदार्थं प्रति उपसर्जनं कथं भवति, अन्य पदार्थं प्रति भवति। एवं
एतस्य विषये अत्र विचारः सञ्जातः। तो इत्थम् एतद् विषये अत्र किञ्चित् कथनम् अत्र वर्तते प्रदीपकारस्यापि। तद्विषये वयं पश्यामः। अत्र यत् कथनमस्ति भाष्यकारस्य, यद्यधातोः इवर्णं भवितव्यमेव तस्य अणादेशेन युगणेच इति इत्युक्तं वर्तते। अत्र किञ्चित् विचारयति कैयटः। कथयति यथा कुमार्यौ इति, ननु मणि पाणि इति इत्यादौ अधातोः पूर्वसवर्ण दीर्घबाधनार्थः यण्माभूत्। अर्थात् मणि मणिः मणि मणयः, पाणिः पाणि पाणयः एवं रूपेण तत्र विषये तत्र उच्यते। यत् पूर्वसवर्ण दीर्घबाधनार्थः अत्र यण्माभूत् धातुना इवर्णस्य विशेषणे प्रयोजनमस्ति इति कश्चन ब्रूते। तद्विषये अत्र कैयटः समाददाति। एवं तर्हि इयङ् बाधनार्थत्वात् यणादेशस्य अधातोः इयङो अप्रसंगात् अधातु निवृत्त्यर्था धातु ग्रहणस्य अनुवृत्तिर् न भवति एवं अत्र चिन्तितम्। अत्रैव इयङ् बाधनार्थत्वादिति प्रतीकमादाय नागेशः कथयति उत्सर्ग समानदेशाः अपवादा भवन्ति। अर्थात् यस्मिन् स्थले उत्सर्गस्य प्रवृत्तिर्भवति तस्मिन्नेव निमित्तोद्देश्यस्थले अपवादस्यापि प्रवृत्तिर्भवति इति उपसर्गाः समानदेशाः अपवादा भवन्ति इति कथनस्य आशयः। अयं च न्यायः श्नमकज् बहुषु व्यभिचरितः वर्तते। तेषु मित्त्वेन प्राक्टेरिति पदेन पुरस्तात् इत्यनेन च तद्बाधेऽपि अन्यत्र अप्रवृत्तौ किमपि प्रमाणं नास्ति। वस्तुतः तद्भावेऽपि कस्यापि नाप्राप्त्य संभवात् बाध्य सामान्य चिंतायां तत् अपवादत्वमपि संभाव्येत। तस्मात् अनुवृत्ति सामर्थ्यात् इति यद् भाष्यकारस्य कथनं वर्तते तत् निपातानाम् अनेकार्थत्वात् आवृत्ति सामर्थ्यात् इत्थं भवितुमर्हति इति कृत्वा एतत् कथनं भगवता भाष्यकारस्य विद्यते। तो एवं रूपेण एतस्य विवेचनं जातम्। अग्रे तापि अपरं सूत्रं वर्तते वर्षाभ्वश्च। वर्षाभ्वश्च इति सूत्रविषये तावत् कथयति काशिकाकारः, वर्षाभू इत्येतस्य अजादौ सुविपरतः यणादेशः भवति। वर्षाभौ वर्षाभः। अत्र वर्षाभू इत्यत्र चेष्णधातु ब्रूमाविर्भुङ् इति सूत्रेण आदेशस्य प्राप्तिरासीत्, किन्तु एतत् सूत्रं तत्प्रवाद्य अत्र यणकार्यं विदधाति। तेन वर्षाभौ वर्षाभः पुनर्भश्चेति वक्तव्यं। पुनर्भौ पुनर्भः इति अपरं वार्तिकं वर्तते। कारापूर्वस्यापि इष्यते, तेन कराभू इत्यत्रापि भवति। कारापूर्वस्यापि भू, तेन कराभौ कराभः। तो एवं रूपेण एतस्य व्याख्यानम् अतीव सामान्य रूपेण काशिका ग्रन्थे वर्तते। भाष्यकारः अपि किमपि अधिकं न वक्ति। वर्षाभू पुनर्भश्च इति वार्तिकं प्रस्तूय तं साधयति। कथयति वर्षाभू इत्यत्र पुनर्भू चेति वक्तव्यम्। यथा वर्षाभू इति भवति तो वर्षाभू पुनर्भश्च इति एवं भूतं सूत्रं करणीयम् इत्यर्थः। तेन किं स्यात्, वर्षाभौ इति भवति, पुनर्भौ इत्यपि भवति। पुनर्भौ पुनर्भः, यथा वर्षाभौ वर्षाभः इत्यस्य सिद्धिः भवति तर्हि पुनर्भौ पुनर्भः इत्यत्रापि सिद्धिः जायते। अत्यल्पमिदमुच्यते। भवतः कथनं यद् वर्तते तत् अल्पम् अस्ति। तर्हि किं करणीयम्? वर्षाभू पुनर्भस् इति न करणीयम्, अपितु वर्षादृण्कार पुनर्पूर्वस्य भुवः इति वक्तव्यम् इति भाष्यकारस्य कथनं वर्तते। अर्थात वर्षापूर्वकात् भूधातोः, दृण्पूर्वकात् भूधातोः, कारपूर्वकात् भूधातोः, पुनः पूर्वापूर्वकात् भूधातोः यण् भवति एवं वक्तव्यम्। वर्षाभौ वर्षाभः, दृण्भौ दृण्भः, कारभौ कारभः, पुनर्भौ पुनर्भः। तो एवं रूपेण एतत् यत् वार्तिक भाष्यवार्तिकं वर्तते तत् न्यूनपूर्वकं वर्तते। अथवा एवमपि वक्तुं शक्यते यत् वर्षाभू इत्यत् वर्षा शब्दः
तत्र प्रयुक्त स्वभिन्न प्रातिपदिकानां तत्र उपलक्षणं भवति। तेन यत्र यत्र भूपूर्वकत्वं पूर्वकात् पदात् यण् दिश्यते तत् सर्वमपि आदाय वर्तते। तदेव स्वरूपम् आदाय अत्र तत्र उपलक्षणस्य स्वरूपम् अत्र स्व वचसा अत्र उक्तं भगवता भाष्यकारेण, यत्र वर्षा दृन् कार पुनः पूर्वस्य भुवः यण् भवति इत्येव उक्तं वर्तते। अत्र कैयटोऽपि कथयति वर्षासु भवति इति वर्षा भू, वर्षा वा भवते इति प्राप्नोति। वर्षा भू औषधि विशेषः, दृण्भू शब्दः तत्र अंदु दृण्भू इति निपातनात् भवति। अत्र तु भू शब्दस्य आनर्थक्या न भूसिद्ध इत्यत्र ग्रहणाभावात् यणादेशात् सिद्ध्यति। अत्र यणादेश विषये अत्र किंचित् कथयति नागेशः। कथयति ओसुपि इत्यनेन भवति यणादेशः न तु वर्षा भोस्य इत्यनेन इति तस्य कथनम्। इदं चिन्त्यं धातुत्वाभावात् उमगः अप्राप्तौ इको यणच इत्येव यण सिद्धे। अर्थात यच्चेत् भू इति धातुर्नास्ति तर्हि धातुत्वेन अग्रहणात् ओसुपि इत्यादि नाम अत्र प्रवृत्तिरेव न स्यात्। फलतः अत्र यणकार्यं इको यणच इत्यनेनैव सिद्ध्यति इति वदति। किंच दृन्निति नान्तः उपपदे भुवः क्युपि निष्पन्न दृण्भू शब्दार्थं वार्तिके दृण्भू ग्रहणस्य आवश्यकत्वात् इत्थं कथनम् अपि चिन्त्यं वर्तते। इत्थम् अत्र कैयटः अत्र अदृण्भू इति विषये अत्र स्वीयं विचारम् अत्र प्रास्तौत्। अत्र वार्तिके पूर्वग्रहणं परिभाषालभ्यार्थानुवादः इत्यपि उक्तं वर्तते। अत्र अन्दु दृण्भू इति निपातनात् इति विषये अत्र चिन्त्यम् इति कथनं वर्तते। किंच इत्यादिना दृण्यति नान्ते नान्ते उपपदे भुवः क्युपि इति अत्र तात्पर्यं किमस्ति। कैयटः अत्र निपातात् अंदु दृण्भू इति सूत्रेण निपातनात् तस्य सिद्धिं मन्यते। नागेशश्च दृण्पूर्वकात् भू शब्दात् तत्र क्युप् प्रत्ययं मन्यते। तेन दृण्भू इति निपातनात् न वर्तते, अपितु अत्र स्वयमेव अस्मात् अत्र दृण्पूर्वकात् भू धातोः अत्र क्युप् प्रत्यये सति दृण्भू इति सिद्ध्यति इति कथनस्य आशयः। वार्तिके पूर्वग्रहणं परिभाषालब्धार्थानुवादः, वार्तिके यत् ग्रहणं वर्तते केवल अनुवादः वर्तते। एतस्य विषये किं चिन्तनीयम्? नागेशस्य कथनं वा साधु, अथवा अत्र कैयटस्य कथनं वा साधु इति तावत् वयं विचारयामः। अत्र तावत् अंदु दृण्भू इति विषये यत् चिन्तनमस्ति तद्विषये एव पूर्वम् अस्माभिः चिन्त्यते। तत्र अंदु अत्र अंदु दृण्भू इति किमपि वार्तिकं वर्तते। तत्र एतत् चिन्तनमस्ति। तद् विषयम् आदाय अत्र कैयटः एवम् उक्तवान्। नागेशः अत्र तथा चिन्तितवान्। वस्तुतः एतद् विषये एवं विचारणीयमस्ति यत्
उणादि निष्पन्नाः शब्दाः अपि तत्र तावत् किं भवन्ति ते तत्र अव्युत्पन्नाः कथ्यन्ते। तर्हि तद्दृष्ट्या अत्र नागेशस्य कथनं वर्तते दृढ इति पदं चेत् क्वचित् प्रसिद्धं वर्तते पृथक्तया तत्पूर्वकात् भूधातुः किप् प्रत्ययः अपि भवितुम् अर्हति इति धिया अत्र नागेशस्य कथनं वर्तते। निपातनात् स्वीकारेऽपि न कश्चन दोषः यतो हि अत्र भूशब्दः तत्र अनर्थकः वर्तते इति अनेन उक्तं वर्तते। तो भूशब्दस्य अनर्थकत्वं तत्र भूशब्दः कश्चन तत्र भूमिवाची वा अन्यद्वाची वा वर्तते न तु धातुरूपः। फलतः तत्र क्विप् प्रत्ययस्य अभावात् अत्र दृढभू इति निपातकथनं कैयटस्य अनुचितं नास्ति इति बोध्यम्। चेत् भू इति धातुः सार्थकः स्वीक्रियते तदा भवितुम् अर्हति। अतएव भूशब्दस्य अनर्थकत्वात् या भूशब्दस्य धातुरूपत्वाभावात् न भूसुदियो इति निषेधस्य प्रवृत्तिः न भवति। तेन दिनभौ इत्यत्र यणकार्यं वर्षभौ इत्यादि भवति इति बोध्यम्। तो एवं रीत्या एतस्य सूत्रस्य विषये विचारः सञ्जातः। अग्रे तावत् सूत्रं भवति हुष्णवोः सार्वधातुके। हुष्णवोः सार्वधातुके इति सूत्रविषये तत्र तावत् चिन्तयति अत्र काशिकाकारः। सः कथयति हु इत्येतस्य अङ्गस्य श्नु प्रत्ययान्तस्य अनेकाचः असंयोगपूर्वस्य अजादौ सार्वधातुके परतः यणादेशः भवति। यथा अत्र जुह्वति जुह्वतुः तत्र जुह्वतु जुह्वत् सुन्वन्ति सुन्वन्तु असुन्वन्। तो जुह्वति इति अत्र लट्लकारे भवति झी प्रत्यय अत्र अतादेशः भवति अदभ्यास अत्र सिजभ्यस् वेदभ्य इत्यत्र सूत्र अत आदेशः। एवं जुह्वतु इति लोट लकारे अजुह्वत इति लंग लकारे। एवं सुन्वन्ति विष्णु प्रत्यांत विषय एवं चिंतनमस्ति। सुन्वन्ति सुन्वन्तु असुन्वन् अत्रापि तथैव लकाट लट लकारस्य सुन्वन्ति लोट लकारस्य सुन्वन्तु लंग लकारस्य असुन्वन् इति प्रयोगः भवति। अत्र सर्वत्रापि उष्णवो सार्वधातुके त्रेण यण कार्यं भवति। उष्णवो इति किं यो युवति। यो युवति अत्र यु धातुः रो रुवति इत्यत्र रु धातुः। एतत् यङ् लुगन्तस्य प्रयोगः अयं वर्तते। तेन रो रु यो यु इत्यत्र झि प्रत्यये तस्य स्थाने अदादेशे झस्य स्थाने अदादेशे अति इति भवति। अत्र यण कार्यं उष्णवो इत्यनेन न प्राप्तिर्न भवति। कथमिति न तु अत्र हु इति स्वरूपं वर्तते न तु उष्णु इति स्वरूपं वर्तते। फलतः अत्र यङ् उवङ् सति यो युवति रो रुवति इति प्रयोगः जायते। इदमेव हुष्णु ग्रहणं ज्ञापकं भाष्यमपि यङ् लुगस्ति। अत्र एतत् प्रयोगं यद् हुष्णवो इति कथनं वर्तते तेन ज्ञायते यत्र यङ्लुक् प्रयोगः केवलं छन्दसि एव न भवति अपि लोके भवति। भाषामपि यङ्लुङ् अस्ति इति छन्दसि छन्दस्युभयथा इति आर्धातुकत्वादेव यणादेशस्य अत्र अप्रसंगः। न च यङ्लुगन्तात् अन्यत् प्रत्युदाहरणम् उवर्णन्तम् अनेकाज संयोगपूर्वं सार्वधातुके विद्यते। केवलं यङ्लुगन्ते वर्तते इति कृत्वा एतदुदाहरणं वर्तते। तत्सामर्थ्यादेव यङ्लुगन्तस्य भाषायामपि प्रयोगः भवति न केवलं छन्दसि इति अनेन आयातम्। सार्वधातुके परे यः भवति तेन जुह्वतुः जुह्वुः अत्र लिट् लकारः अत्र न भवति यण् प्राप्तिर्न भवति। असंयोगपूर्वस्य इत्येव आप्नुवन्ति। आप्नुवन्ति अत्र यद्यपि श्नु भवति किन्तु अत्र संयोगपूर्वत्वम् अस्ति इति कृत्वा न जायते। राप्नुवन्ति इत्यत्रापि न भवति। तो एवं एतत् सूत्रे विषये अत्र काशिकायां चिन्तितम्।
भाष्यकारः अत्र कथं चिन्तयति एतद्विषये कथयामः। भाष्यकारः कथयति हुष्णुग्रहणानर्थक्यम् अन्यस्य अभावात्। हुष्णु इति ग्रहणस्य आवश्यकता एव न वर्तते। सार्वधातुके यण् भवति इत्येव कथनीयम्। तो सार्वधातुके यण् सार्वधातुके परे यण् भवति इति कथनात् हुष्णु इत्यनयोरेव ग्रहणं भवति, अन्यस्य ग्रहणं न भवति। अतः अत्र हुष्णुग्रहणम् अत्र अनर्थकमेव इति प्रतिपादितम्। किं कारणम्? अन्यस्य अभावात्। अन्यस्य अभावात् अत्र ग्रहणं व्यर्थम्। न हि अन्य सार्वधातुके अस्ति यस्य यणादेशः स्यात्। उच्यते ननु चायमस्ति याति वाति इति तु वर्तते। उच्यते किङ्गित्यनुवर्तते। इदं तर्हि याता वाता अत्र प्राप्नुयात्। अचि इति वर्तते। एवं तर्हि यान्ति वान्ति इत्यत्र प्राप्नुयात्। तत्रापि व्योर इति वर्तते। एमपि धियन्ति पीयन्ति अत्रापि प्राप्नोति। तत्र उच्यते ओर इति वर्तते। तो एमपि सुन्वन्ति सुवन्ति रुवन्ति इत्यत्र सुधातु रुधातु यः तत्र तुदादिगणे वर्तते तत्र तु प्राप्नुयात्। तदा उच्यते अनेकाचिति वर्तते। तो एवमपि अयुवन् अरुवन् इत्यत्रापि प्राप्नोति। तदा उच्यते एतदपि अटः असिद्धत्वात् एकाच् भवति। तर्हि उच्यते प्रोरुणुवन्ति अत्र प्राप्नोति। तदा उच्यते असंयोगपूर्वस्य इत्यनुवर्तते। अत्र संयोगपूर्वत्वं वर्तते इति कृत्वा न प्राप्नोति। यङ् लुगर्थं तर्हि हुष्णुग्रहणं कर्तव्यम्। भाष्यकारः वदति यङ् लुगन्तम् अनेका संयोगपूर्वम् उवर्णान्तम् अस्ति तत्र स्यात् तत्र न भवेत् इति कृत्वा एतत् उदाहरणं वर्तते। तदर्थमिदं युवं यो युवतीनां वृषभं भवतु रोरवतीनां। तो एवं अत्र यण्कार्यं न स्यात् इत्यर्थम् अत्र उच्यते। यङ् लुगर्थम् इति चेत् तन्न उच्यते। यङ् लुगर्थम् इति भवान् वदन्ति विष्णुवोः ग्रहणं वर्तते तद् उचितं नास्ति। किं कारणम्? आर्धातुकत्वात् सिद्धम्। आर्धातुकत्वम् इति सिद्धं भवति। कथम् आर्धातुकत्वम्? आर्धातुकत्वं कथं स्यात्? यतो हि यत् तु सार्वधातुकस्य विषयः। अत्र आर्धातुकत्वं कथं स्यात्? उच्यते छन्द तत्र उभयथा छन्दसि छन्दसि विषये तत्र सर्वं भवति। सार्वधातुक संज्ञा भवति अर्धातुक संज्ञा भवति। तर्हि अर्धातुक संज्ञा स्यात् उभयथा छन्दसि इति वचनात्। अन्येपि हि धातु प्रत्ययाः छन्दसि उभयथा दृश्यन्ते। तदा उच्यते एतद्विषये एवं तर्हि सिद्धे सति यद् हुष्णुग्रहणं करोति तद् ज्ञापयति आचार्यः भाषायामपि यङ् लुङ् भवति। न केवलं तत्र छन्दसि। तो एवं किम एतस्य ज्ञापने प्रयोजनम्? तो बेभिदीति चेच्छिदीति इत्येतस्य लोकेऽपि प्रयोगः स्यात्। एतदर्थम् अत्र हुष्णुवोः सार्वधातुके हुष्णुवोः ग्रहणम् अत्र कृतं वर्तते। एवं रूपेण अत्र भाष्यकारः सम्यक्तया एतद्विषये प्रतिपादितवान्। अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।